श्री हयग्रीवाष्टोत्तरं रेवतीरागम्। हयग्रीवो महाविष्णु केशवो मधुसूदनः गोविन्दः पुण्डरीकाक्षो विष्णुर्विश्वम्भरो हरिः आदित्यः सर्ववाक्की सर्वाधारः सनातनः निराधारो निराकारो निरीशो निरुपद्रवः निरञ्जनो निष्कळङ्गो नित्यदृप्तो निरामयः चिदानन्दमयः साक्षी शरण्यः सर्वदायकः श्रीमान् लोकत्रयाधीशः शिवः सारस्वतः परतः वेदातर्ता वेदनिधि वेदवेद्य पुरातनः पूर्णपूरयिता पुण्यकीर्तिपरात्परः परमात्मा परं ज्योति परेश भारगपरः सर्ववेदात्मको विद्वान् वेदान्तभारकः सकलोपनिषत् वेद्यो निष्कळः सर्वशास्त्रद्रकृत् अक्षमादा ज्ञानमुद्रा युक्तः स्तोवरप्रदः पुराणपुरुषश्रेष्ठः शरण्य परमेश्वरः शान्तो दान्तो जितक्रोधो जितामित्रो जगन्मयः जन्म मृत्यु हरो जीवो जयतो जाट्यनाशनः जब प्रियो जब स्तुत्यो जापग प्रियकृत् प्रभुः विमलो विश्वरूपश्च विश्वगोप्ता विधिस्तुतः विधीन्द्र शिव संस्तुत्य शान्तिदः शान्तिभारकः श्रेयप्रद श्रुतिमय श्रेयसां पतिरीश्वरः अच्युतो नन्दरूपश्च प्राणद प्रतिविभतिः अव्यक्तो व्यक्तरूपश्च सर्वसाक्षी दामोदरः अज्ञाननाशको ज्ञानी पूर्णचन्द्रसमप्रभः ज्ञानतो वाक्पतिर्योगी योगी सर्वकामतः महायोगी महामौनी मौनी च श्रेयसां नितिः हंस परमहंसश्च विश्वगोप्ता विराट् स्वराट् शुद्धस्फटिकसङ्गासो जटामण्डलसंयुतः आदिमध्यान्तरहितः सर्ववाकीश्वरे स्वरः नामष्टोत्तरशतं हयग्रीवस्य यः पठेत् वेदान्तशास्त्राणां भारककविः वाचस्पति समो भुक्त्या सर्वविद्याविशारदः मगधैश्वर्यमासाद्य कलत्राणि च पुत्रकान् अवाप्य सकलान् भोगनन्दे हरिपदं व्रजेत् इति श्रीपराशरपुराणे अगस्त्यनारदसंवादे हयग्रीवाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। श्री लक्ष्मी हयग्रीवर திருவடிகளே சரணம் சரணம் சரணம்.